ॐ नमो भगवते वासुदेवाय। चतुर्थस्कन्धः अथ एकोनत्रिंशत्तमोऽध्यायः। प्राचीनबर्हिरुवाच भगवस्तेवजोऽस्माभिर्नः सम्यगवगम्यते कवयस्तद्विजानन्ति न वयं कर्ममोहिताः। नारद उवाच पूरुषं पुरञ्जनं विद्याद्यद्वन्यक्तात्मनः पुरम् एकद्वित्रिचतुष्पादं बहुपादमपादगम् यो विज्ञादाह्यदस्तस्य पुरुषस्य सखेश्वरः यन्न विज्ञायते पुंभिर्नामभिर्वा क्रियागुणैः यदा जिङ्घृष्यन् पुरुषः कार्त्स्न्येन प्रकृतेर्गुणान् नवद्वारं द्विहस्ताघ्रे तत्रामनुदसाद्विति बुद्धिं तु प्रमदां विद्यान् ममहामदीयत्कृतं यामधिष्ठाय देहेऽस्मिन् पुमान् भुङ्क्ते क्षभिर्गुणान् सखाय इन्द्रियगणाज्ञानं कर्म च यत्कृतं सख्यस्तद्वृत्तयः प्राणः पञ्चवृत्तिर्यथोरगः बृहद्बलं मनोविद्यार् उभयेन्द्रियनायकम् पाञ्चाल पञ्चविषया यन्मध्ये नवखं पुरम् अक्षिणीनासिके कर्ण्यौ मुखं शिश्ननु गदावती द्वे द्वे दारवौ बहिष्यादि यस्तिन्द्रियसंयुतः अक्षिणीनासिके अस्यन् इति पञ्चपुरकृताः दक्षिणा दक्षिणकर्ण उत्तरा चोत्तरस्मृतः पश्चिमे इत्यधो द्वारौ गुदं शिश्नमिधोच्युत कद्योता विमुखी चात्र नेत्रे एकत्र निर्मिते रूपं विभ्राजितं ताभ्यां विचष्टे चक्षुषेश्वरः नलिनी नालिनी नासे गन्धः सौरभ उच्यते क्राणो वधूदो मुख्यास्यं विपणो वाग्रसविद्रसः आपणो व्यवहारोऽत्र चित्रमन्दो बहुधनं पितृहुर्दक्षिणः कर्ण उत्तरो देवहु स्मृतः प्रवृत्तं च निवृत्तं च शास्त्रं पञ्चालसंज्ञितं पितृयानं देवयानं श्रोत्राश्रुतधरात् व्रजेत् आसुरीमोक्मपादाव्य व्यवायो ग्रामीणां रतिः उपस्थो दुर्मदः प्रोक्तो निदृदुर्गुद उच्यते वैशासनं नरगं पायुर्लुब्धकोन्दौ तु मे शृणु हस्तपादौ पुमांस्ताभ्यां युक्तो यादि करोति च अन्तःपुरं च हृदयं विष्णुचिर्मन उच्यते तत्र मोहं प्रसादं वा हर्षं प्राप्नोति तद्गुणैः यथा यथा विक्रियते गुणातो विकरोति वा तदा तदोपदृष्टात्मा तद्वितीरनुकार्यते देहो रथस्त्विन्द्रियाश्वः संवत्सरयो गतिः द्विकर्मचक्रस्त्रिगुण ध्वज पञ्चासु बन्धुरः मनोरश्मिबुद्धिसूतो हृन्निधो द्वन्द्वकूबरः पञ्चेन्द्रियार्थप्रक्षेप सप्तधातुवरूर्धतः आकुतिर्विक्रमो बाह्यो मृगतृष्णां प्रधावति एकदशेन्द्रियच्चमुः पञ्चसूना विनोदकृत् संवत्सरन्द्रवेगः कालो येनोपलक्षितः तस्याहानिह गन्धर्वो गन्धर्व्यो रात्रय स्मृताः हरन्द्यायु परिक्रान्त्य षष्ट्युत्तरशतत्रयं कालकन्या जरा साक्षात् लोकस्तानाभिनन्दति स्वसारं जगृहे मृत्युः क्षयाय यवनेश्वरः आधयो व्याधयस्तस्य सैनिको यवनाश्वराः भूतोपसर्गाशुरयः प्रज्वारो द्विविधो जरः एवं बहुविधैर्दुःखैर्दैवभूतात्मसम्भवैः क्लिश्यमानः शतं वर्षं देहे देहि तमोवृतः प्राणेन्द्रियमनोधर्मान् आत्मनद्यस्य निर्गुणः शेदे कामलवन्द्यायन् ममोहिमिति कर्म कृत् यदात्मानमविज्ञाय भगवन्तं परं गुरुं पुरुषस्तु विसज्जेद गुणेषु प्रकृते स्वदृक् गुणाभिमानिः सदा
कर्माणि कुरुते वशः शुक्लं कृष्णं लोकितं वा यथा कर्माभिजायते शुक्लात् प्रकाशभूयिष्ठां लोकानाप्नोति कर्हिचित् दुःखोदर्कान् क्रियायासं तमः शोकोत्कटान् क्वचित् क्वचित् पुमान् क्वचिच्च स्त्री क्वचिन्नो भयमन्ददीः देवो मनुष्यस्तिर्यग्वा यथा कर्मगुणं भवः शुक्परीतो यथा दीना सारमेयो गृहं गृहं चरन् विन्दति यद्दिष्टं दण्डमोदनमेव वा तदा कामाशयो जीवा उच्चावजपदा भुभ्रमन् उपर्यद्धो वा मध्ये वा यादिदिष्टं प्रिया प्रियं दुःखेष्वेकतरेणापि दैवभूतात्महेतुषु जीवस्यन्यव्यवच्छेदः स्याचेतत्तल्प्रिय प्रतिक्रिया यदा हि पुरुषो भारं शिरसा गुरुमुद्वहन् तं स्कन्देन स आधत्ते तदा सर्वा प्रतिक्रियाः प्रतीकारः कर्माणां कर्म केवलं द्वयं ह्यविद्योपसृतं स्वप्ने स्वप्न इवानख अर्थे ह्यविद्यमानेऽपि संसृतिं न निवर्तते मनसालिङ्गरूपेण स्वप्ने विचरतो यथा अधात्मनोर्धभूतस्य यदोऽनर्थः परम्परां संसृतिस्तद्व्यवच्छेदो भक्त्या परमया गुरौ वासुदेवे भगवति भक्तियोगः समाहितः सद्रीचीनेन वैराग्यं ज्ञानं च जनयिष्यति सोचिरादेवराजर्षे स्यादच्युत कदाश्रयः शृण्वद श्रद्ददानस्य नित्यदा स्वादयदीयदः यत्र भागवता राजन् साधवो विशदाशयाः भगवद्गुणानुकथन श्रवणव्यग्रचेतसः तस्मिन् महमुखिरता मधुभिच्चरित्र पीयूषशेषसरिदः परिदः स्रवन्ति तायेऽपि वन्द्य विदृशो नृपगाढकर्णैः तानत्प्रविशन्त्य शनत्रिड्भयशोगमोकाः एतैरुपद्रद्रुतो नित्यं जीवलोकस्वभावजैः न करोति हरेर्नूनं कथामृतनिधौ रतिं प्रजापतिपति साक्षात् भगवान् गिरिशो मनुः दक्षादय प्रजाध्यक्ष नैष्टिकासनकादयः मरीचिरत्र्यहिङ्गिरसौ पुलस्त्य पुलः क्रतुः भृगुर्वसिष्ठ इत्येते मन्ददा ब्रह्मवादिनः अद्यापि वाचस्पतय स्तपो विद्या समाधिभिः पश्यन्तोऽपि न पश्यन्ति पश्यन्तं परमेश्वरं शब्दभ्रमिणि दुष्पारे चरन्त उरुविस्तरे मन्त्रलिङ्गैर्व्यवच्छिन्नं भजन्तो न विदुः परं यदा यमन्युगृह्णाति भगवानात्मभाविदः स जहादिमदिं लोके वेदे च परिनिष्ठितां तस्मात् कर्मसु बर्हिष्मन् ज्ञानादर्थकाशिषु मार्थदृष्टं कदा शोस्त्र स्पर्शिष्वस्पृष्टवस्तुषु स्वलोकं न विदुस्ते वै यत्र देवो जनार्दनः आहुर्धूम्रधियो वेदं स कर्ममगतमद्विदः आस्तीर्यदर्भै प्राग्रग्रैः कार्त्यन्येन क्षितिमण्डलं स्तब्धो बृहद्वदन्ताग्नानि कर्मणैवाशियल्परं तल्कर्म हरितोषं यस्ता विद्या तन्मतिर्ययाम् हरिर्देहभृदात्मात्मा स्वयं प्रकृतिरीश्वरः तत्पादमूलं शरणं यदक्षेमो नृणामिह स वै प्रियतमश्चात्मा यादो नभयमन्वपि इति वेद स वै विद्वान् यो विद्वान् स गुरुर्हरिः नारद उवाच प्रश्न एवं हि संचिन्नो भवतः पुरुषर्षभ अत्र मे वदतो गुह्यं निशामय सुनिश्चितं क्षुद्रञ्जरं सुमनसां शरणे मिदित्वा रक्तं षडङ्क्रिगणमसामसुलुब्धकर्णम् अग्रे मृगानः सुतृपो विगणय्य यान्दं पृष्ठे मृगं मृगयलुब्धबाणभिन्नम् सुमनः समधर्मणां स्त्रीणां शरणम् आश्रमे पुष्पदुगन्धवल् क्षुद्रतमं काम्यकर्म विपाकजं कामसुखलभं जैहौपस्त्यादि
विचिनन्दं मिथुनीभूय तदभिनिवेशितमनसं षडङ्कृगणसामगीत वदमिदो मनोहरवनितादिजनां लापेष्वदित्तरामदि प्रलोभितकर्णमग्रे वृकयुधपदात्मनम् आयुर्हरदोखेदान्ध्रान् काललविशेषानविगण्य गृहेषु विहरन्तं पृष्ट एव परोक्षमनुप्रवर्तो लुब्धग कृतान्तोऽन्तःशरेण यमिह पराविद्यति तमिममात्मनं महोराजन् भिन्नहृदयं द्रष्टुमर्हसीति सत्वं विचक्ष्य मृगचेष्टितमात्मनोऽन्ध चित्तं निषच्च हृदि कर्णधुनीं च चित्ते जह्यङ्गनाश्रमसमत्तमयूधयाधं प्रणीहि हंस शरणं विरमक्रमेण राजोवाच श्रुतमन्वीषितं ब्रह्मन् भगवान् यदभाषद नैतज्जानन्त्युपाध्याय किं न ब्रूयुर्विद्युद्यति संशयोऽत्रत्तु ते विप्र संच्छिन्नत्तल्कृतो महान् ऋषयोऽपि हि मुह्यन्ति यत्र नेन्द्रियवृत्तयः कर्माण्यारभते येन पुमानिह विहायतम् अमुत्रात्म्येन देहेन जुष्टानि स यशनुते इति वेदविदां वादः श्रूयते तत्र तत्र कर्म यत्क्रियते प्रोक्तं परोक्षं न प्रकाशते नारद उवाच येनैवारभते कर्म तेनैवामुत्र तत्पुमान् भुङ्क्ते ह्यव्यवधानेन लिङ्गेन मनसा स्वयं शयानमिमुत्सृज्य श्वसन्तं पुरुषो यथा कर्मात्मन्याहिदं भुङ्क्ते तादृशेनेतरेण वा ममैते मनसा यद्य दशावकमिति ब्रुवन् गृह्णीया तत्मुमान् राधं कर्म येन पुनर्भवः यथानुमीयते चित्तम् उभयैन्द्रिये हितैः एव प्राग्देहजं कर्म लक्ष्यते चित्तवृत्तिभिः नानुभूतं स्वकानेन देहेनादृष्टमश्रुतं कदाचिदुपलभ्येत यद्रूपं यादृगात्मनि तेनास्य तादृशं राजं लिङ्गिनो देहसम्भवं श्रद्धस्त्वाननुभूतोऽर्थो न मनःस्पृष्टमर्हति मन एव मनुष्यस्य पूर्वरूपाणि शंसति भविष्यतस्भद्रं ते तदैव न भविष्यतः अदृष्टमश्रुतं चात्र क्वचिन्मनसि दृश्यते यदा तदानुमन्तव्यं देशकालक्रियाश्रयं सर्वे क्रमानुरोधेन मनसीन्द्रियगोचराः आयान्ति वर्गशो यान्ति सर्वे समनोसो जनाः सत्वैकनिष्ठे मनसि भगवत्पार्श्ववर्तिनि तमश्चन्द्रमवसि वेद उपराज्यावभासते नाहं ममेदि भावोऽयं पुरुषे व्यवधीयते यावद्बुद्धिमनोक्षार्थ गुणव्यूहो ह्यनादिमान् सुप्तिमूर्छोपदापेषु प्राणायन विघातदः नेहतेहमिति ज्ञानं मृत्युपज्वारयोरपि गर्भे बाल्येऽप्यपौक्षल्या देशादशविधं तदा लिङ्गं न दृश्यते यून कुच्वां चान्द्रमसो यथा अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायदो विषयानस्य स्वप्नेनर्थागमो यथा एवं पञ्चविधं लिङ्गा त्रिवद्घोषोडश विस्तृतम् एष चेतनायुक्तो जीव इत्यभिधीयते अनेन पुरुषो देहानुपादत्ते विमुञ्जति हर्षं शोकं भयं दुःखं सुखं चानेन विन्दति तदा तृणजलूकेयं नापयात्युपयाति च न त्यज्येत् म्रियमाणोऽपि प्राग्देहामिति मतिं जनः यावदन्यं न विदेद व्यवधानेन कर्मणां मन एव मनुष्येन्द्र भूतानां भवभावनं यदा क्षयचरितान् ध्यायन् कर्माण्याचिनुते स्कृत् सदि कर्मण्यविद्यायां बन्धकर्मण्यनात्मनः अधस्तदपवार्थं भज सर्वात्मना हरिम् पश्यंस्तत्तदात्मकं विश्वं स्थित्युत्पत्त्यपयात्यतः मैत्रेय उवाच भागवतमुख्यो भगवान् नारदो हंसयोर्गतिं प्रदर्श्य ह्यमुमान्त्र्य सिद्धलोकं तदोगमत् प्राचीनबर्हिराजर्षिः प्रजासर्गाभिरक्षेण आदिश्य पुत्रानगमत्त पसे कपिलाश्रमम् तत्रैकाश्रमणा वीरो गोविन्दचरणाम्भुजं विमुक्तसङ्गोऽनुभजन् भक्त्या तत्साम्यतामगात् एतदध्यात्मपारोक्ष्यं गीतं देवर्षिणा नख यश्रावयेद्यशृणुयात् स लिङ्गेन विमुच्यते
एतन्मुकुन्द यशसा भुवनं पुनानं देवर्षि वर्यमुखनिःसृतमात्मशौचं यः कीर्त्यमानमधिगच्छति पारमेष्ट्यं नास्मिन् भवे भ्रमति मुक्तसमस्तबन्धकाम् अध्यात्मपारोक्ष्यमिदं मयाधिगतमद्भुतम् एवं स्त्रियाश्रमः पुंसः छिन्नो मुत्र च संशयः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे विदुरमैत्रेय संवादे प्राचीन बहिर्नारद संवादो नाम एकोनत्रिंशत्तमोऽध्यायः सर्वत्र गोविन्द नाम संकीर्तनं गोविन्द गोविन्द नारायण अखिल गुरु भगवन् नमस्ते।